Hare Krishna. Shri Ambarish Maharaj prayers. Srimad Bhagavatam 9th canto 5th chapter verse number 3 to 11. Ambarish उवाच. त्वमग्निर्भगवान् सूर्यस्त्वं सोमो ज्योतिषां पतिः त्वमापस्त्वं क्षितिर्व्योमा वायुर्मात्रेन्द्रियाणि च सुदर्शन नमस्तुभ्यं सहस्राराच्युतप्रिया सर्वास्त्रघातिन् विप्राय स्वस्ति भूयायिडस्पते. त्वं धर्मस्त्वमृतं सत्यं त्वं यज्ञोऽखिलयज्ञभुक् त्वं लोकपालः सर्वात्मा त्वं तेजः पौरुषं परम्. नमः सुनाभाखिलधर्मसेतवे ह्यधर्मशीलासुरधूमकेतवे त्रैलोक्यगोपाय विशुद्धवर्चसे मनोजवायाद्भुतकर्मणे गृणे. त्वत्तेजसा धर्ममयेन संहृतं तमः प्रकाशश्च दृशो महात्मनां दुरत्ययस्ते महिमा गिरां पते त्वद्रूपमेतत् सदसत्परावरं. यदा विसृष्टस्त्वमनञ्जनेन वै बलं प्रविष्टो जितदैत्यदानवं बाहूदरोर्वङ्घ्रिशिरोधराणि वृच्छन्नजस्रं प्रधने विराजसे. सत्वं जगत्राणखलप्रहाणये निरूपितः सर्वसहो गदाभृता विप्रस्य चास्मत्कुलदैवहेतवे विधेहि भद्रं तदनुग्रहो हिनः. यद्यस्ति दत्तमिष्टं वा स्वधर्मो वा स्वनुष्ठितः कुलं नो विप्रदैवं चेत् द्विजो भवतु विज्वरः. यदि नो भगवान् प्रीता एकः सर्वगुणाश्रयः सर्वभूतात्मभावेन द्विजो भवतु विज्वरः. हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे. श्री अंबरीश महाराज प्रेयर्स की जय. ग्रंथराज श्रीमद् भागवतम की जय. हरे कृष्ण.